अद्य कृष्णन् महाभागा नागत न आगता स्वामीजी। भवतां पार्श्वे पुस्तकं नास्ति? लक्ष्मीतन्त्रम् अस्ति। लक्ष्मीतन्त्रं वर्तते। श्रीकण्ठभाष्यम् अपि भवता आदेयम् एवम्। अत्र न लभ्यते। अच्छा, लक्ष्मीतन्त्रम् अस्माभिः पाठ्यक्रमे दशमध्यायपर्यन्तं वर्तते। जी। तथापि अस्माभिः अग्रे द्वित्रिषु अध्यायेषु तस्य किञ्चित् समीचीनं वर्तते। भवान् हिमाचले एव स्थितः? हिमाचले अस्मि स्वामीचरण। तत्र किं लाक्डौन् वर्तते? लाक्डौन् सदृशम् हिमाचले एव नास्ति। मम एवं न श्रुतं यत् हिमाचले लाक्डौन् वर्तते। जी। अच्छा, ओम पद्मानने पद्मिनि पद्मपत्रे पद्मप्रिये पद्मदलाय दाक्षी विश्वप्रिये विश्वमनोनुकूले त्वत्पादपद्मं मयि सन्निधत्स्व। अद्य कः अध्यायः? दशमः? न जानामि, बहुदिनानन्तरम् आगतोऽस्मि। लक्ष्मी तंत्रे स्वामी जी 12वां अध्याय, आज 12th चैप्टर। 12वाध्यायः। गतोऽध्याये दिवाकर महाभाग। जी जी स्वामीचरण। अत्र प्रयोजनं किमस्ति अस्य परव्यूहादि विग्रहाणां जी किं वर्तते, अस्य प्रयोजनं किमस्ति इति मीमांसितम् आसीत्। जी तत्र मध्य अधिकारभेदेन जी उत्तमाधिकारिणः परे व्यूहे अधिकृताः सन्ति, मध्यमाः पुण्यतारतम्येन, ते अधिकारस्य पुण्यतारतम्येनैव भवति। तो अनया रीत्या ते मध्य परा उत्तमाधिकारिणः मन्दाधिकारिणः मध्याधिकारिणः तेषाम् उपकाराय भगवता एवं विधा व्यूहकल्पना वर्तते इति अत्र जी दत्तमासीत्। अद्य शक्रः पृच्छति, चित्शक्तिरेव ते शुद्धा यदि जीवः सनातनः, क्लेशकर्माशया स्पर्शा कथमस्य सरोरुहे, क्लेशा के कथिते प्रोक्ता कर्म कीदृक्ष किं विधम्, आशयो नाम को देवी किं ते तत् किं फलं स्मृतं, सिन्धुकन्ये तदेतन्मे ब्रूहि तुभ्यं नमो नमः, सर्वज्ञेन त्वदन्येन वक्तुमेतद्धि शक्यते। यदि तव मते यथा भवत्या प्रोक्तं यत् शक्तिरेव सनातनः जीवः शुद्धा चित् शक्तिरेव,
जीवः जी चित्शक्तिरेव तर्हि तस्य शुद्धस्य चित्शक्तेः विपाक क्लेशकर्म आशयैः स्पर्शः कथं भवति। अत्र यथा पातञ्जलानां मते क्लेशकर्म विपाक आशयैरपरामृष्टः क्लेश कर्म विपाक इति स्थाने कर्म मात्रम् उल्लिखितम्। क्लेश कर्म विपाकाशयैरपरामृष्टः पुरुषविशेषः ईश्वरः। अत्र जी संक्षिप्त क्लेश कर्म विपाक, तो कर्म विपाक एकस्मिन्नेव पदे जी संक्षिप्तमस्ति। आशयैः अस्य चित्शक्तिः यदि शुद्धजीवत्वेन सनातनजीवरूपेण वर्तते तर्हि एभ्यः क्लेश कर्म विपाकाशये यस्य स्पर्शः कथं वर्तते और किं नाम क्लेशाः कति प्रोक्ताः और किं कर्म जी कतिविधः कर्म भवति आशयः किं भवति तस्य किं फलं भवति इति अर्जुनः प्रष्टुम् इच्छति। योगसूत्रे यत् पुरुषेषु नानासु कश्चित् क्लेशकर्म विपाक आशयैरपरामृष्टः पुरुषविशेषः ईश्वरः भवति। जी सिन्धुकन्ये तदेतन्मे ब्रूहि तुभ्यं नमो नमः। अहं नारायणी देवी स्वच्छन्दचिन्मयी स्वतन्त्रा निरवध्याहं विष्णोः श्रीरनपायिनी। यत् शक्तिरेव सनातनः जीवः इति पृष्टः भगवती कथयति। अहं महालक्ष्मी नारायणी देवी। अत्र नारायणी इति नारायणी पदम् उभयथा संगतं भवति। स्त्री प्रत्ययः अत्र नारायणस्य स्त्री इत्यस्मिन् अपि भवति और नारायण एव यदानीं स्वयं स्त्री रूपं विभर्ति तर्हि अपि ङीष् प्रत्ययः लगति। अहं नारायणी देवी ये अस्माभिः तत्र किं सौभाग्यभास्करस्य व्याख्यानावसरे अधीतम्। अहं नारायणी देवी स्वच्छंद विग्रह। अहं नारायणी देवी स्वच्छंद विग्रह स्वतंत्रा स्वच्छंद चिन्मयी स्वतंत्रा निरवध्याहं विष्णु श्री अनपायिनी। अनपायी नाम अविनाभावभूता। यः अविनाभावः भवति यस्य विना अन्यस्य स्थितिर्न भवति तद्भवति अविनाभाव संबंध। अनपायिनी विष्णोः अनपायिनी श्री ये अहम् अस्मि इति महालक्ष्मी भगवती ब्रवीति। स्वतंत्रा निरवध्या तत्र ये शुद्धा इति यत् प्रोक्तं सा अहमेव। ईश ईशितव्यभेदेन द्विधा रूपं मया कृतं। ये पुरा अध्याये यत् प्रोक्तं भव्यभावत और ईश ईशितव्य इति यत् पुरा प्रोक्तम् आसीत् तस्य पुनरावृत्तिः जाता। ईश ईशितव्यभेदेन ईशः ईशयित्री ईशितव्यः यस्य शासनं भवति स्वयमेव अहम् आत्मानं द्विधा विभजामि। ईशितव्यं च तद्भिन्नं स्वच्छन्दाद्येव मे द्विधा। तो तत्र द्विधा विभागे कश्चित् मम प्रेरकत्वं नियोजकत्वं वा नास्ति। अस्ति चेत् तत्र ईशितव्यं नियम्य न नियम्यः नियामकः इति नियमः वर्तते। नियम्य नियामक ईशितव्यभेदः मया स्वेच्छया पुरीकृतम्। चित्शक्तिरेव एका भोक्त्राख्यापरा भोग्यादिरूपिणी कालकाल्यादिभेदेन सा द्विधा भेदिता मया। या एका चित्शक्ति भवति ये आदौ भगवती स्वात्मानं परिचाययति। शक्रः पृच्छति यदि ते शुद्धा जीवः सनातनः चित्शक्तिरेव तो क्लेशकर्मपाकाशादिभिः अस्य परामर्शः कथं भवति कथं च किं च कर्म किं च क्लेशः किं च विपाकः किं च आशयः एवं ये उपोद्घातः वर्तते। उपोद्घातः नाम यस्य गृहे किञ्चित् तक्रं याजमानः कश्चित् गच्छेत् चेत् तम् आदौ पृच्छति भवतां गृहे गावः सन्ति गावः दुग्ध्या दुग्धं प्रयच्छन्ति न वा। तो साक्षात् तक्रं देहि इति न उच्यते।
तद्वत् भगवती स्वयं स्वात्मानं परिचाययति। अहम एका नारायणी देवी स्वच्छ स्वच्छंद चिन्मयी ईशी ईशितव्यभेदेन अहम स्वयं स्वात्मानं द्विधा विभजामि। तो तत् द्विधा विभाग हेतु कश्चित् अन्यः नास्ति। अहम स्वयमेव स्वात्मानं स्वेच्छया ईशी ईशितव्यभेदं मूरीकरोमि। चित्शक्तिरेका भोक्ता भोक्तराख्या पराभोग्यादिरूपिणी काल काल्य विभेदेन सा द्विधा भेदिता मया। तो एका चित्शक्ति ही भोक्ता भोक्त्री वा परा भोग्यादिरूपिणी। आगमेष्वपि सिद्धान्तः वर्तते भोक्ता एव भोग्यरूपेण सदा सर्वत्र अवस्थिता। सा एका चित्शक्तिः भोक्त्री भोग्यादिरूपिणी परा भवति। सा कालरूपेण काली काल काल्य विभेदेन कालः भवति कलयति इति कालः शब्द संख्यानयोग काल शब्द कालः काल्य विभेदेन कालः परिणाम हेतु अपि कालः यह परिणमति तच्च कालः तच्च काल्यः काल काल्य विभेदेन सा द्विधा भेदिता मया। का चित् शक्ति एका चित् शक्ति तत्र काल्यात्मिका शक्तिर्मोहिनी बंधिनी तथा प्रकृति सविकारैषा चित् शक्तिर्बध्यते अनया। काल्यात्मिका शक्ति ही मोहिनी बंधिनी भवति। सप्तशत्यां वर्तते कणमोक्षादितान् मोहात् पीड्यमानान् अभिक्षुधा मनुष्य मनुज व्याघ्रा किन्तु ते नहि केवलम्। तद् वर्तते रात्रिसूक्ते प्रथमे चरित्रे। प्रथम चरित्रं भगवत्या महाकाल्या एव तावत् वर्तते। कणमोक्षादितात् मे एतान् पीड्यमानान् अभिक्षुधा मोहिता मोहिताश्चैव मोहमेषन्ति चापरे तामुपैहि महाराज शरणं परमेश्वरी। सा परमेश्वरी काल्यात्मिका शक्ति सा मोहिनी बंधिनी भवति बंधकरी। अनया एव भगवतः सृष्टिः प्रचलति। अनया मोहिता स्वे स्वे व्यापारी जनाः प्रयुञ्जन्ते अस्य बन्धनकरी अपि भवति। सा प्रकृतिः सविकारेषा चित्शक्तिर्बध्यते नया। सा चित्शक्ति अनया बध्यते। अत्र बन्धनं नाम संकोचमापद्यते। संकोचा वा आश्यानं वा स्थौल्यं प्राप्नोति। क्लिश्यते येन रूपेण चित्शक्तिर्भोक्तृताङ्गता सक्लेशः पंचधा गेयो नामान्यस्य च मे शृणु। येषां मते चित्शक्तिरेव जीवः। यथा प्रत्यविज्ञायां वर्तते चितिसंकोचात्मा चित्तम् चितिरेव चेतनपदादवरूढः चितिसंकोचात्मा चित्तम्। चित्तं नाम चित्तेन तदवच्छिन्नं यत्किमपि भवति तद् उपहितं चैतन्यं जीवः। सा एव चित्शक्तिः यदानीं काल्यात्मिका वर्तते यदानीं कालरूपेण वर्तते तदानीं सा तो शुद्ध कालरूपा। काल्यरूपेण यदानीं वर्तते तदानीं सा भवति काल्यात्मिका भवति। तत्र काल्यात्मिका इत्यस्य काली आत्मिका इति विच्छेदः स्यात्। मोहिनी बंधनी मोहिनी और बंधनी बंधकरी भवति। सा एव चित् शक्तिः शुद्धा स्वसंवित मात्रतया या वर्तते सा अनया संपृक्ता कार्कश्यम अर्थात स्थौल्यं प्राप्नोति। ये तंत्रालोके लिखितं विमर्श शक्तिः अविद्या संसर्गेण अविद्या संयोगेन आश्यानतां प्राप्ता किं भवति विकल्पः भवति। सा एव काली विकल्पात्मिका। क्लिश्यते येन रूपेण चित्शक्तिर्भोक्तृतां गता सक्लेशः पंचधा गेयो। इदानीं एतावता प्रोक्तं कि केन हेतुना ये चित्शक्ति शुद्धा चित्शक्ति जीव सनातनः क्लेश कर्म विपाकाशयैः केन कर्मणा निबध्यते। स्पष्टं भवति न वा? जी समझ। भवतां स्वास्थ्यं मध्ये समीचीनं न प्रतीयते। समीचीनम् एव। शैथिल्यं वर्तते
कृष्णन् केवि कृष्णन् महाभागा अपि कथयति स्म अहं किञ्चित् ज्वरार्तोऽस्मि शिथिलोऽस्मि वा इति न ज्ञायते। क्लिश्यते तेन रूपेण। अच्छा, इदानीं किं नाम क्लेशः? येन रूपेण चित्शक्तिः भोक्तृतां गता क्लिश्यते। स क्लेशः पञ्चधा ज्ञेयो नामान्यस्य च मे शृणु तमो मोहो महामोहस्तमिस्रो यन्दसंज्ञिता। अत्र अविद्या यत् पातञ्जलेषु यत् पञ्चविधः क्लेशः प्रोक्तः तस्य अत्र प्रसङ्गः नास्ति। अविद्या अस्मिता रागद्वेष अभिनिवेशः। अविद्या अस्मिता रागद्वेष अभिनिवेशाः पञ्चक्लेशाः भवन्ति। अत्र क्लेश इति पदं भिन्नतया परिभाष्यते। अत्र मन्ये भागवते यः क्लेशः वर्तते प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। तो भागवतेषु सात्वतसंहितायां पाञ्चरात्रागमे क्लेशः नाम भवति तमो मोह महामोह तमिस्रो यन्दसंयुक्तः अविद्या पंचपरवैशा तमसो गतिरुत्तमा। तो पंचविधः यत् अविद्या नहीं, ये तो एक एव वर्तते। अविद्या अविद्या अस्मिता रागद्वेष इति अत्र स्पष्टतया न परिभाषितं, किन्तु क्लिश्यते येन क्लेशः पञ्चधा ज्ञेयः। तमो मोहो महामोह तमिस्रः अंधतमिस्रः। अविद्या अंधः अविद्या, ये पंचविधा अविद्या पंचपरवैशा पंचविधा अविद्या भवति क्लेशः। तमसो गतिरुत्तमा, ये तमसः जायते अत एव अस्य क्लेश इति नाम। असंज्ञेन्यपि चित्शक्तिः शुद्धाप्यपरिणामिनी आविद्धमात्मनो रूपं नैर्मल्येन विभर्ति सा। असंगनी अपि या चित्शक्तिः संगरहिता शुद्धा अपरिणामिनी विकारादिरहिता आविद्धमात्मनो रूपं आत्मनः नैर्मल्येन आत्मनो आविद्धं रूपं सा विभर्ति चित्शक्ति। तो तदानीं चित्शक्तिरपि सर्वथा लोपः न भवति। अविद्यादिभिः विद्धाः अपि चित्शक्तिः यथावत् प्रवर्तते। तो शक्रः पृच्छति व्याहतामिव पश्यामि चित्शक्ति क्लेशसंगितं मुह्यते इव मनोमेत्य तं मोहं छिन्दि पद्मजे। पुरा प्रोक्तं यत् अस्य क्लेशकर्म आशा इत्यादिभिः स्पर्शः कथं भवति। भगवती कथयति अहमेव स्वात्मानं काल्यभेदेन स्वात्मानं विभजामि तेन पंचविधः क्लेशः जायते। तो क्लेशेन चित्शक्तेः क्लेशसंगितं व्याहतामेव पश्यामि। यदि चित्शक्तेः क्लेशेन वेदः न भवति, आविद्धं यदि न भवति, तो तर्हि तु क्लेशः तत्र स्पष्टुं न। यौगिकानां मते अपरामर्शः इति शब्दः वर्तते। अपरामृष्ट पुरुषविशेषः, अपरामृष्टः पुरुषविशेषः ईश्वरः। चित्शक्तिः यतो हि स्वयं चित्शक्तिः स्वयं स्फुरत्तावादेपि एवमेव चित्शक्तिरेव स्वयं स्वात्मानं विभजते। मुह्यतीव मनोद्य शक्रः स्पष्टतया अधिगन्तुं न शक्नोति। श्री पुनः ज्ञापयति स्वतन्त्रा सर्वसिद्धीनां हेतुश्चात्र महाद्भुता शक्तिर्नारायणस्याहं नित्या देवी सदोदिता। तत् कथं एवं भवति? शिवदृष्टि इत्यस्मिन् अस्माभिरधीतं। तत्र भूते वर्तमानः अपि अहं भौतिकः नास्मि। तत् कथम् एवं? तत्र कथयति सिद्ध सोमानन्दपादः यत् स्वप्रभावेण अहम् ईदृशोऽस्मि। गीतासु अपि उच्यते पश्य मे योगमि अहं तेषु न ते मयि पश्य मे योगमैश्वरम्। अत्र भगवती कथयति तत्सर्वं मम महात्म्येन भवति। स्वतन्त्रा सर्वसिद्धीनां हेतुश्च अत्र महाद्भुता चितिस्वतन्त्रा विश्वसिद्धिहेतुः इति प्रतिभिज्ञा हृदयकारः। प्रतिभिज्ञा हृदये और अन्यत्र एक शक्ति सूत्रम इति नाम प्रसिद्धं। प्रतिभिज्ञा हृदयस्य एव दक्षिणेषु आन्ध्रादिषु शक्तिसूत्रम् इति पर्यायः भवति। शक्तिसूत्राणां किञ्चित् पाठभेदपूर्वकं नैकानां शक्तिसूत्राणां
सौभाग्यभास्कर टीकायां ललिता सहस्रनाम्नां सौभाग्यभास्कर टीकायां अनेकानां दशाधिकानां तत्र उल्लेखः वर्तते। तो सा सर्वसिद्धीनां विश्वसिद्धि यत् प्रोक्तं विश्वसिद्धीनाम् अत्र पाठभेदः विश्वसिद्धीनामपि वर्तते। सर्वसिद्धीनाम् अत्र केषाञ्चित् मते विश्वस्य खट्त्रिंशत् तत्त्वात्मकस्य एव सर्व इति पदेन निर्देशः। विश्वम् इति पदेन अपि षट्त्रिंशत् तत्त्वात्मकस्य प्रपञ्चस्य एव निर्देशः। किन्तु अत्र सर्व इत्यनेन भूतभौतिकं लौकिकं यत्किमपि प्रपञ्चं विद्यते अत्र अस्मिन् किं वर्तते भाव्यभवत् रूपं यत् प्रपञ्चः वर्तते सर्वेषां सिद्धीनां हेतुः अहमेव चित्शक्तिरूपिणी महाद्भुता। किमत्र अद्भुतं किं कि सा शक्तिः अहम् अस्मिन् व्यापारे विश्वसिद्धीनां व्यापारे केनापि अनपेक्षेण स्वातन्त्र्येण इव स्वातन्त्र्येण अहं प्रवृत्ताः भवामि। अहं नारायणस्य भगवतः शक्ति नित्या सदोदिता देवी। विश्वसिद्धि इति पक्षे सृष्टि स्थिति संहार तिरोधान अनुग्रह इति पंचकृत्यानां विश्वसिद्धि इति पर्यायः भवति। अहं पंचकर्मसु अग्रे तस्यामे पंचकर्माणि इति प्रोक्तं। तो पंचकर्मसु सृष्टि संहार तिरोभाव इत्येतेषां हेतुभूता महाद्भुता अहं नारायणस्य शक्तिः। सदोदिता अर्थ न दृष्टुर्दृशेः विपरिलोपो विद्यते अविनाशित्वात्। तत्र सदैव संविदेश पंचदशी मते संविततै वर्षर्तुआयनैः नोदेति नास्तमायाति संविदेशा स्वयं प्रभा। अतएव सदोदिता। तस्या मे पंचकर्माणि नित्यानि त्रिदशेश्वर तिरोभावस्तथा सृष्टिः स्थितिः संहृतिरेव च। अनुग्रह इति प्रोक्तं मदीयं कर्म पंचकम् एतेषां क्रमशो व्याख्यां कर्मणां शक्रमे शृणु तत्र नाम तिरोभावो अन्यदभावः प्रकीर्त्यते। तस्याः मम इत्थं भूतायाः नारायणस्य शक्तेः नित्यायाः मे पंचकर्माणि विश्वसिद्धिः हेतुः विश्वसिद्धि पदेन पंचानां कर्मणां विवक्षा वर्तते। नित्यानि त्रिदशेश्वर नित्यानि अत्र नित्यानि इति पदं भवति आगमे नमः शिवाय सततं पंचकृत्य विधायिने। पंचकृत्यानां सातत्यं भवति। पंचकृत्यानां सातत्यं भवति। तो तत्र यथा पूर्व वैदिकेषु अपि वर्तते सूर्याचन्द्रमसौ धाता यथा पूर्वम् अकल्पयत्। तो यथा पूर्वं नाम पुरा सृष्टेः पुरा यथा आसीत् सृष्टिकाले तथैव प्रलयस्य अत्यये प्रलयकालस्य अत्यये यथा पूर्वम् अकल्पयत्। प्रलयश्च यथा पूर्वं भवति। तो वेदस्य अपि वेद शब्द ब्रह्मणः नित्यत्वात् यथा पूर्वम् अकल्पयत् इत्यस्मिन् किं प्रमाणं निरपेक्षरव श्रुति प्रमाणम्। यदि इदानीं सम्पूर्णं कारणार्णवे विलीनं भवति तस्य कश्चित् दृष्टान्यः दृष्टा न भवति। अतएव वेदमन्त्राः श्रुतयः प्रलयेपि सूक्ष्मरूपेण सन्ति। प्रलयात्ययेपि हिरण्यगर्भः ब्रह्मणः हृदये शब्दब्रह्मात्मतया वेदस्य सञ्चारः भवति। तेन स सृष्ट्योपयोगी ज्ञानं तेन तस्य भवति। तेन स भूरादिलोकानां सर्जनं करोति सृष्टिं करोति। तो तस्या मे पंचकर्माणि अत्र ब्रह्मादीनां यतो हि स्वतन्त्रा प्रोक्तम् अत्र स्वतन्त्रा सर्वसिद्धिनां हेतुः अहं स्वतन्त्रा। तो तत्र ब्रह्मादीनाम् अपि नियोजकत्वम् एव भगवत्या। यथा युद्धादौ राजभिः नियुज्यन्ते सैनिकाः। यदि सैनिकाः विजिता
राज्ञां विजयः इति सर्वो जनः कथयति। यदि सैनिकः पराजिताः राजा पराजितः इति कथयति। जी तद्वत् इहापि साम्राज्ञी श्री या भगवती वर्तते महालक्ष्मी भगवती तस्या एव प्रेरिता ब्रह्मादयः स्वे स्वे व्यापारे प्रवर्तन्ते। तत् सौन्दर्यलहर्यामपि वर्तते क्षणचलितयोः भूलतिकयोः। तो आपाततः भगवत्या एव पंचकृत्य विधायित्वम्। तच्च पंचकृत्यं कीदृशं नित्यं जी तिरोभावः सदा सृष्टिस्थितिः संहृतिरेव च। अत्र तिरोभावः अत्र अस्मिन् प्रसंगे अत्र व्युत्क्रमेण भवति, व्युत्क्रमेण लिखितं, तथापि अर्थक्रमः बलीयान् भवति इति नियमात् आदौ सृष्टिः तदनन्तरं स्थितिः पश्चात् संहारः तदनन्तरं तिरोभावः तदनन्तरम् अनुग्रहः। अनुग्रह इति प्रोक्तं मदीयं कर्म पंचकम् एतेषां क्रमशो व्याख्यां कर्मणां षट्क्रमेषु यत् पुरा शक्रेण पृष्ठा यत् नित्यः शुद्धः सनातनः जीवः चित्शक्त्यात्मिकः तस्मिन् अविद्या अस्य परामर्शः कथं स्पर्शः कथं भवति कस्य क्लेशकर्म विपाकानां क्लेशकर्म आशयानां सर्वादौ आत्मनः पारमार्थिकं रूपम् आगमिकदृशा आगमिकरीत्या आत्मनः पारमार्थिकं रूपं भगवती शक्राय उपदिशति। जी तत्र नाम तिरो स्वच्छापि सा मदीया हि चित्शक्तिर्भोक्तृसंज्ञिता। तिरोभावा अन्यदभावः परिकीर्त्यते। अन्यदभावः तिरोभावः भवति यत् स्वरूपम् आच्छाद्य तद् व्यतिरिक्तं तद् अननुरूपं कश्चित् अन्यत् भावं यदानीम् ईश्वरः आसादयति। यदा केनोपनिषदि सर्वे देवाः कश्चित् यक्षः तत्र गत्वा सर्वे देवाः यक्षं पृच्छन्ति। देवी अस्मिन् अपि वर्तते देवी अथर्वशीर्षे। जी सर्वे देवाः देवीम् उपतस्थुः काशितं महादेवीति सा ब्रवीत्। तत्र सर्वेषां सद्भावपूर्वकम् असद्भावपूर्वकं द्विविधं रूपम् आत्मनः ज्ञापयते। सच्च असच्च अहं। तो असत् पक्षः किं भवति अन्यदभावः तस्य नाम तिरोभावः। स्वच्छापि सा मदीया हि चित्शक्तिर्भोक्तृसंज्ञिता मदीयया यया शक्त्या वर्तते प्रकृतेर्वशे तिरोभावाभिधानामे सा विद्याशक्तिरुच्यते। सर्वादौ तिरोभावशक्तिः व्याख्यायते। तिरोभावो हि नाम अन्यद्भावः। अन्यद्भावः तर्हि स्वभावः यदानीं तिरः भवति स्वभावस्य आच्छादनं भवति। तिरोभावः भवति आच्छादनं। यदानीं स्वच्छापि सा मदीया हि चित्शक्तिर्भोक्तृसंज्ञिता। सा अत्यंत स्वच्छापि चित्शक्तिः अर्थात निर्मला शुद्धा या शक्तिः भवति सा तिरोभावेन आत्मनः स्वच्छत्वम् अभोक्तृत्वादि स्वभावम् आच्छाद्य सा एव शक्तिः भोक्तृसंज्ञिता भवति। तस्य भोक्ता इति संज्ञा भवति प्रकृतेर्वशे। मदीयया यया शक्त्या वर्तते प्रकृतेर्वशे तिरोभावाविधान। तत्र गीतायामपि वर्तते पश्य प्रलपन् विसृजन् गृह्णन् उन्मिषन् निविशन्नपि नैव किञ्चित् करोमि इति युक्तो मन्येत तत्त्ववित्। तद् यथा तत्र आत्मनः अकर्तृत्व अभोक्तृत्वम् आच्छाद्यते तो तत्र प्रलपन् विसृजन् गृह्णन् उन्मिषन् निविशन्नपि इत्यादिषु इवकारः भवति। प्रलपन्निव विसृजन्निव गृह्णन्निव उन्मिषन्निव इति शाङ्करभाष्ये लिखितम्। तद्वद् इहापि सा शक्तिः यद्यत् स्वच्छा मलवर्जिता निर्मला तर्हि सा भोक्तृसंज्ञां तिरोधानवशात् स्वभावम् आच्छाद्य सा भोक्तृ इति संज्ञां प्राप्नोति। मदीयया यया शक्त्या वर्तते प्रकृतेर्वशे
तिरोभावाभिधानामे सा विद्याशक्ति उच्यते। सा तिरोभावाभिधाना अविद्याशक्ति उच्यते। वैष्णवग्रन्थेषु तिरोभावस्य भवति आवरणशक्ति, प्रभा विक्षेप आवरण इति त्रिविधा शक्तिः परमेश्वरस्य परमेश्वर्याः महालक्ष्म्याः त्रिविधा शक्तिर्वर्तते। तो अत्र मन्ये आवरणशक्तिरेव किं भवति, तिरोभावशक्ति। मदीयं भेदितं रूपं सत्यसङ्कल्पया मया किञ्चिदवशिष्टम्। एवं किं भवान् स्वस्थः, किं स्वास्थ्ये काचित् बाधा वर्तते? दिवाकरः स्वस्थमेव अस्मि। स्वस्थमेव अस्मि स्वामी। अच्छा, स्वस्थः एव। ये केवी महाभागस्य आरोग्यं कुशलं पृच्छताम्। येषां दूरभाषान्तः वर्तते? दूरभाषः वर्तते, पृच्छामि। अच्छा, पाठं चालयामः। मदीयया यया शक्त्या वर्तते प्रकृतेर्वशे तिरोभावाभिधानामे सा विद्या शक्तिरुच्यते। अत्र तिरोभाव कृत्यस्य हेतुभूता शक्तिः का खलु? अविद्या, अविद्या शक्तिरुच्यते। मदीयं भेदितं रूपं सत्यसङ्कल्पया मया यो अवरोहो मदीयस्य वर्णितः प्रथमा पुरा। ये मया सत्यसङ्कल्पया मया स्वरूपं भेदितं, तत्र तिरोधाने एव अन्यद् भावः इति प्रोक्तं। यो अवरोह चितिपदात् संकुचितः रूपः मदीयः ते वर्णितः प्रथमः पुरा। प्रथमे एव ये स्वतन्त्रा सर्वसिद्धीनाम् इत्यादि अत्र पुरा एव मया प्रोक्तं। चित्शक्तिर्जीव इत्येवं विबुधैः परिकीर्त्यते मत्स्वाच्छन्द्यवशादेव तस्य भेदः प्रकीर्तितः। अत्र जीवस्य स्वाच्छन्द्ये कश्चित् अन्यः भेदः नास्ति, किन्तु चित्शक्तिरेव स्वयं अहमेव वातैव प्रवाम्यारभमाणा भुवनानि विश्वा परो दिवा पर एना पृथिव्येतावती महिना संबभूव। अत्र कश्चित् प्रेरकत्वं भगवत्या व्यतिरिक्तं कस्यापि नास्ति। कथं नास्ति? यतोहि स्वयं भगवती ईशिता ईशितव्य इति भेदं स्वयं मूलीकरोति। एकेन रूपेण शासनं करोति, अपरेण रूपेण एकेन रूपेण शास्ता भवति, अपरेण रूपेण शास्यं भवति। दिवाकर महाभागा न सन्ति किम्? सन्ति। अच्छा, तो शास्य शास्त्री रूपेण अहमेव एकला, अहमेव वातैव प्रवाम्यारभमाणा देवी सूक्ते ऋग्वेदे वर्तते। आत्मसूक्ते अहमेव वातैव प्रवाम्यारभमाणा भुवनानि विश्वा परो दिवा परेना पृथिव्येतावती महिना संबभूव। तो एवं कथं? महिना, सा भगवत्या महिमा या भवति, महिना सा शक्तिः मयि सत्यसङ्कल्पया मया भेदितं स्वातन्त्र्यशक्तिः भवति। तया स्वयमेव अहम् अविद्याशक्ति तिरोभाव इत्यादि कृत्यं सम्पादयितुम् अहमेव स्वयम् अविद्यां मूलीकृत्य आत्मनः शुद्ध संविदाकार चित्शक्तिरूपेण स्वयं अवरुहामि। चित्शक्तिर्जीव इत्येवं विबुधैः परिकीर्त्यते मत्स्वाच्छन्द्यवशादेव। स्वाच्छन्द्यं ऋग्वेदे यथा अहम स्वयमेव एतावता महिना संबभूव इत्येव भगवत्या स्वाच्छन्द्यम्। आगता दिवाकर महाभागा सन्ति किम्?
दिवाकर जी। हाँ, अहमस्मि अहमस्मि। अच्छा। शृणोमि स्वाच्छिन्द्यं सर्वं शृणोमि। मत स्वातन्त्र्यवशादेव तस्य भेदः प्रकीर्तितः। अन्यत्र हम्म, आगमेषु अपि स्वातन्त्र्यशक्तिः तिरोधानकरी स्वातन्त्र्यशक्तिः ईश्वरसम्बन्धिनी वर्तते। जी मदीयं चैत्यरूपं यत् सत्सङ्कल्पता सङ्कल्पया कृतं चितिरूपं तु प्रोक्तं पुरा यत् अहमेव चितिरूपेण अहमेव चैत्यरूपेण स्वात्मानं बिभर्मि इति भगवत्या पुरा प्रोक्तम्। जी एतावता चित्रूपं चितिरूपं प्रोक्तं मदीयं यत् चैत्यरूपं सत्यसङ्कल्पया कृतं मया तदेकीकरणं चित्शक्तेः क्रियते तत् यत् जी चैतन्य चैत्यरूपम् अपि यत् मया सत्यसङ्कल्पवशात् कृतं चैत्यरूपम् अत्र इदमांशव्यपेक्षया चैत्यरूपम् अहमंशव्यपेक्षया चितिरूपं चिदात्मकं जी रूपं तो तस्य एकीकरणं मया यद् चैत्यं चैत्यं संपूर्णं चैत्यं भूतभौतिकं प्रपञ्चं मयि चितिरूपे यत् प्रविलाप्यते तच्च मया चित्शक्त्या चित्शक्तिरूपे रूपिण्या एव क्रियते। जी चैत्यरूपस्य यत् मया सत्यसङ्कल्पया मया यत् चैत्यरूपं धृतं तदैव चैत्यरूपं चित्शक्तेः मया तस्य एकीकरणं स्वात्मनि प्रविलापनं तत् मया एव क्रियते। जी अविद्या सा पराशक्तिस्थिरो भाव इति स्मृतः। तो एतावता अविद्या परिभाषिता। अविद्या भवति तिरोभावः। तिरोभावो हि नाम अन्यदभावः। आत्मना यथा चैत्रः आत्मनः चैत्रभावम् आच्छाद्य मैत्रः मैत्रवत् स्वात्मानं प्रकटीकरोति तस्य नाम अनुग्रहः। जी तो तत्वत नित्य शुद्ध बुद्ध मुक्त भूतापि चिशक्ति शुद्धा भूतापि चैत्यादि अविद्यया विद्धम इव स्वात्मानं भावयति और तेन ये बंध हेतु मोह इत्यादि रूपेण जगति जागति प्रक्रिया भवति स्थितिकृत्यं भवति। अविद्या सा पराशक्ति स्थिरो भाव इति स्मृता। सा पराशक्ति तिरो भाव नामनी पंच पर्वाणि तस्यास्तु सन्ति तानि निबोध मे। ये तिरोधानकरी या अविद्या शक्ति भवति तस्य पंचधामानि भवति येषां नामोल्लेखमात्रं क्रियते। तमस्तु प्रथमं पर्वं प्रथमं तमः द्वितीयः अविद्या तृतीया अहंता अविद्या चतुर्थी अस्मिता। अविद्या अस्मिता राग अत्र द्वेष इत्यादिकं लिखितम्। अविद्या अस्मिता राग द्वेष अभिनिवेशाः ये पंच क्लेशाः सन्ति येषां विवरणं श्वः भविष्यति। जी न अस्मिन् इदानीं द्वादश एव चलति। द्वादश तमस्तु प्रथमं पर्वं नामाविद्ये अविद्येति तस्य च। ये के.वी. कृष्णन् महाभागाः स्वस्थाः सन्ति प्रत्युत्तरं स्वस्था सन्ति शरीरे शीतलता अच्छा अच्छा किञ्चित् वर्तते। श्वतः पाठे अच्छा। आगमिष्यामि इति प्रतिपादितम्। ह्यः लिखितम् आसीत् यत् श्वतः पाठे उपस्थास्यामि अद्य नैव आगतः। अस्मिताख्यो महामोहो द्वितीयं क्लेशपर्व। ये अविद्यायाः कति पर्वाणि सन्ति। अत्र जी पर्व नाम यथा वंशे एकैकं कृत्वा यदा अवरोह वा भवति पर्वाणां सन्धिस्थलं जी पर्व अंगुल्यादीनां पर्वाणि यथा भवन्ति तद्वत् जी अविद्यायाः प्रथमः अविद्या नाम अनात्मवस्तुनि अनात्मनि अस्वभूते चैत्ये जीवस्य यामतिः स्वतः अहंतया सैव तमो विद्या च सा स्मृता। यदा अशुचिनी आत्मादौ या आत्मबुद्धिर्भवति योगसूत्ररीत्या यो जी व्यासे
तद्वत् अत्र किञ्चित् भेदः वर्तते। अनात्मनि अस्वभूते, जी अनात्मभूते यत् चैत्ये, चैत्यं भवति इदङ्कारास्पदः, इन्द्रियभूतादिसङ्घातः, तस्मिन् जीवस्य या मतिर्भवति अहन्ता मतिः। ते जी सर्वो जनाः अहं देह इति न कोऽपि जानाति, मम देह इति सर्वो जनः जानाति। प्रत्यय विवेकशीलिनः जी मम कर्णौ, मम हस्तौ, मम पादौ, मम शिरः, एवं शरीरम् इदम् इदं तया जानन्ति। यस्य जी अशुचिनि शरीरादौ शरीरम् इन्द्रियाणि आत्मा पंचभूतानि देहता शरीर अनात्मभूते देहादौ आत्मबुद्धिस्तु देहिना सा विद्या तत्कृतो बन्धस्तन्नाशो मोक्ष उच्यते। वेदांत शास्त्रे भी शरीरे शरीरम् इन्द्रियाणि आत्मा पंचभूतानि सूक्ष्मता येषु अनात्मभूतेषु यत् अहं बुद्धिर्भवति तस्य नाम अविद्या। अविद्या। ठीक। स्वीकृते हन्तया चैत्ये मानो यस्तत्र जायते अस्मिताख्यो महामोह। यत् मानः तत्र यत् चैत्यतया स्वीकृते अहन्तया यन्मानं भवति। सर्वो जनाः इदानीं शिरसि तोदा भवति, सर्वो जनाः कथयति मम शिरसि वेदना वर्तते। जी मम शिरसि वेदना, मम इति षष्ठी इत्यनेन अहं शिरः इति न कोऽपि कथयति। जी मम शिरसि वेदना वर्तते, अतः तत्र सम्बन्धे नैव किञ्चित् भेदः समायाति। भेदग्रहपूर्वकम् एव येषाम् उल्लेखः भवति। किन्तु अनात्मभूते यदानीं देहादौ आत्मबुद्धिः यदानीं भवति, पुत्र कलत्र वित्त और गेहादिषु एषु सत्सु अहं भवामि, एषु सत्सु अहं न भवामि इत्यागारका या अहन्ता भवति तस्य नाम अस्मिता। जी अस्मिताख्यो महामोहो द्वितीयं क्लेशः पर्वतत्। तो पुरा महामोह इति नाम्ना यस्य यत् प्रोक्तमासीत् तत् अस्मिता एव। योगसूत्रोक्त अस्मिता एव अस्मिन् सात्वतसंहितायां महालक्ष्मीतन्त्रे महामोह इति पदेन निर्दिष्टम्। जी चैत्यचैतन्ययोरेकभावापत्तिरविद्यया। चैत्ये चिदवस्तुः, चैत्यं जडं भवति, चेतनं भवति, चेतनमेव। चेतने जडे चैतन्यबुद्धिः, चैतन्ये जडबुद्धिः, अस्य नाम भवति अविद्या। अत्र नाम अविद्या भवति, अस्य हेतुरपि अविद्या एव भवति। हेतुहेतुमद्भावः अपि वर्तते। मोहोस्मिता महामोह इति शब्दैर्निगद्यते। मोहो नाम अस्मिता। अस्मिता। मोह अस्मिता भवति महामोह इति शब्दे। मोह तत्र मोह भवति अस्मिता, अस्मिता महामोह भवति और अविद्या भवति मोह। महामोहो इति शब्दैर्निगद्यते। सुखानुस्मृतिर्हेतुर्या वासना अस्मितया हिता। ये सुखानुस्मृति या वासना भवति, मोह स्पष्टम्, अस्मिता जी जी स्वामी। मोह एव अस्मिता इति पदेन निगद्यते। यत् अत्र एवम् अस्य पदसंगतिः स्यात्। यत्र पातञ्जलादिशास्त्रेषु यत् अस्मिता इति पदेन निर्दिष्टं तदैव मोह इति अस्मिन् शास्त्रे तस्य नाम मोह भवति। जी इदानीं सुखानुस्मृति हेतुर्या वासना अस्मितया हिता। सुखानुशयी रागः इति पातञ्जलः योगशास्त्रे। अत्र सुखानुस्मृति हेतुः, सुखानुशयी रागः, अत्र सुखस्य या अनुस्मृतिर्भवति। एवं मोदकम् आस्वाद्य मे अहं मे सौख्यम् अभूत् इति आकारका या स्मृतिर्भवति, सा वासना अस्मितया हिता। सा वासना कथं भवति? अस्मितया। राग सुखानुशयी रागे या भवति सा अस्मिता इत्यनेन आधीयते। और दुःखे या वासना भवति दुःखानुस्मृतिः बालकः ये दुग्धेन दग्धः दग्धमुखः बालकः
तक्रमपि फूत्कृत्य पिबति यतोहि मुखदाहादि तस्य स्मृतिः किमपि श्वेतं तरलं दृष्ट्वा तस्य स्मृतिः उपतिष्ठति तो जी। तद्वद् दुःखस्य या अनुस्मृतिर्भवति सा च वासना अस्मितया भवति अस्मिता अत्र रागस्यपि हेतु रागस्य अनुस्मृतेरपि हेतु सुखस्य अनुस्मृति रूप रागस्यपि हेतु और दुःखस्य अनुस्मृति रूप दुःखस्य अनुस्मृति रूप द्वेषस्य अपि हेतुभूता अस्मिता जी। अस्मितया नो चेत् अस्मितया भवति यथा विक्षिप्तानां बालानां पुरा किमभूत् तस्य स्मृतिः न भवति बालकाः पृथुकाः भवन्ति पाठशालादौ तो अध्यापकेन किमर्थं कुट्टितम् इति न जानन्ति जी। यः अध्यापकेन पठितं न स्मरति कुट्टितं स्वभूते पुनः विस्मरते पुनः कुट्यते यदि अस्मितया भवति तत्र दुःखानुशयी द्वेष्यवस्तुषु प्रताडनादिषु यत् अस्मिताया अनुस्मृतिर्यद् भवति सा अस्मितया भवति सा च अस्मिता किं क्लेश एव अर्थात् अस्मिन् वैशिष्ट्यं वर्तते रागस्यापि रागो रञ्जविषयस्तृतीयं क्लेशपरव एव च दुःखानुस्मृतिर्हेतुर्या वासना अस्मितया हिता सो राग सुखानुस्मृति वासना और दुःखानुस्मृति वासना दुःखस्य अनुस्मृतेर्वासना अनुस्मृति हेतुः या वासना भवति जी। वासना दुःखस्य निराचिकीर्षायाः वासना सर्वत्र सर्वेषु प्राणिषु निसर्गता भवति जी। सर्वो जनाः परमानंद में आनन्दस्य प्राप्तिः स्यात् मम दुःखस्य प्रहाणं स्यात् इति निसर्गता एव जानन्ति तस्य कृते शास्त्राध्ययनं किमपि तन्न अपेक्षते रागस्य स्मृतिहेतुः द्वेषस्य स्मृतिर्हेतुः भवति अस्मिता जी। रागद्वेष अस्मिता महामोह इति पदेन अत्र निर्दिष्टम् जी। सद्वेषो द्वेष्य विषयश्चतुर्थं क्लेशपर्व यत् रागः तृतीयः अविद्या अस्मिता रागः तो रागः अपि वासनया अस्मितया भवति द्वेषस्य अस्मितया भवति सद्वेषो द्वेष्य विषयश्चतुर्थं क्लेशपर्व यत् द्वेषो हि नाम दुःखानुशयी द्वेषः सुखानुशयी रागः दुःखानुशयी क्लेशः दुःखं जिहासतो योगैः प्रेप्सतश्च सुखं यथा सद्वेषो द्वेष्यविषयः चतुर्थं क्लेशपर्व चतुर्थं भवति द्वेषः दुःखं जिहासतो योगैः प्रेप्सतश्च सुखं तथा अंतरायैर् वित्रासो मध्ये यो नाम जायते अंधाख्यो अभिनिवेशः स पंचमं क्लेशपर्व तत् राग अविद्या परिभाषिता अस्मिता परिभाषिता रागः परिभाषितः द्वेषः परिभाषितः इदानीं किं भवति अभिनिवेशः पंचमः परिभाष्यते जी। सर्वो जना दुःखं जिहासति जी। द्वेष्य विषयश्च चतुर्थं यत् क्लेशपर्वं भवति तत् सर्वेषाम् अनिष्टं भवति सर्वो जनाः मे सुखम् एव स्यात् अहं कदानीमपि दुःखी न स्याम् इति सर्वेषां मनसि वासना भवति तो तदन्तरायेर वित्रासो दुःखप्रहाणे ये अंतराया विघ्नाः तेभ्यः यः वित्रासः जायते दुःखत्रयाविघातात् जिघासा तदपघातके हेतु इत्यादि सांख्यकारिकासु यद् लिखितं तदन्तरायेर वित्रासो मध्ये यो नाम जायते ये दुःखप्रहाणे सुखस्य आसादने या यः अंतरायः भवति तस्य अंतरालवर्ती भवति अभिनिवेशः योगिषु पातंजलेषु यत् अभिनिवेशः नाम स एव अत्र अंधः इति अंधतामिश्रम् अंध इति पदेन निर्दिष्टं तद्भवति पंचमं क्लेशपर्व
जी पातञ्जलेषु अस्य किमविधानम्? अविद्यास्मिता रागद्वेष अभिनिवेशः। लक्ष्मीतन्त्रे येषां पर्यायाः किं सन्ति? अविद्या, तमिस्र, अन्धतामिस्र, मोह, महा अन्धता, मोह, पुरा किमासीत्? मोह महामोह, मोह महामोह, तामिस्र अन्धतामिस्र इत्यादि अस्मिन् तन्त्रे एतेषामेव अविधानानि सन्ति। व्याख्या च किञ्चित् भिन्नं वर्तते। अंतराये यः वित्रासः भवति, दुःखप्रहाणे सुखासाधनस्य अंतराये विघ्ने विघ्नेभ्यः यः भीतिर्भवति तस्य नाम अभिनिवेशः। अभिनिवेशः। ये प्रयत्नेऽप्यकुसीदस्य इत्यादि योगशास्त्रे यथा परिभाषितं तस्मात् किञ्चित् भिन्नम् अस्य परिभाषा अस्मिन् लक्ष्मीतन्त्रे वर्तते। जी देहात्मतया बुद्ध्या अग्रे भवता पठ्यते। देहात्मतया बुद्ध्वा ततस्तादात्म्यमागतः रञ्जनीयमभिप्रेप्सुर्जिहासुश्च तथेतरत् तदन्तराय वित्रस्तस्तत्प्रतीकारमाचरन् इष्टस्य प्राप्तये निष्ठाविघाताय च चेतनः यदयं कुरुते कर्म त्रिविधं त्रिविधात्मकं तत्कर्मगदितं सद्भिः साङ्ख्ययोगविचक्षणैः। तत्र विशारदै इति पाठः। अन्तरायेण अन्तराय वित्रासः यद्भवति विघ्नानाम्, अत्र अन्तरायः इति केवलं सुखासाधन दुःखप्रहाणे अन्तरायः अभिप्रेतः। ये ते अन्तरायाः यत् प्रोक्तं योगसूत्रे ये अन्तरायाः सन्ति तेभ्यः किञ्चित् भेदः अत्र विद्यते। तत्र योगे तु वर्तते निद्रा आलस्य प्रमाद व्याधिस्त्यान आलस्य निद्रा आलस्य प्रमाद व्याधि अविरति भ्रांत दर्शन अलब्ध भूमिकत्वादि नव अंतरायाणां तत्र पृथक परिभाषा वर्तते। जी अत्र केवलम् इष्टप्राप्तये अनिष्टविघाताय यत् ये अंतरायाः सन्ति येषाम् इष्टप्राप्त्यर्थम् अनिष्टप्राप्त्यर्थं ये अंतरायाः विघ्नानि जायन्ते तेभ्यः या भीतिर्भवति तस्य नाम अभिनिवेशः इति परिभाषितम्। यदयं कुरुते कर्म त्रिविधं त्रिविधात्मकं, त्रिविधं नाम अनिष्टमिष्टमिश्रं च, यद्वा शुक्ल अशुक्ल कृष्ण, शुक्ल कृष्ण अशुक्ल कृष्ण त्रिविधं कर्म भवति। गीतासु अपि वर्तते किम् अक्लिष्ट क्लिष्टमिश्रं च त्रिविधं कर्मणां फलं भवत्यत्यागिनां प्रीत्य न तु सन्यासिनां क्वचित्। तो त्रिविधं कर्म ये कुर्वन्ति तत्कर्म गदितं सद्भिः साङ्ख्ययोगविचक्षणैः तत्प्रसूतं सुखं दुःखं तदा दुःखसुखात्मकं विपाकस्त्रिविधः प्रोक्त तत्त्व शास्त्रविशारदैः। तो इदानीं क्लेश इत्येतेषां व्याख्यानं जातम्। इदानीं कर्म अविद्या व्याख्याता, क्लेशानां पंचक्लेशानां विवरणं जातम्। अविद्या क्लेश, इदानीं कर्म विपाकाशयः यद्वा कर्म विपाकः। तो त्रिविधं यत् कर्म क्रियते शुक्ल नहीं क्लिष्टम अक्लिष्टम मिश्रम त्रिविधं कर्म तत्कर्म गदितं सद्भिः सांख्ययोग विचक्षणे। सांख्ययोगादौ ये अत्र सांख्ययोग विचक्षणे सांख्य विचक्षणे योग विचक्षणे तस्य नाम कर्म भवति। नहि कश्चित् क्षणमपि जातु तिष्ठत्य कर्मकृत्। गीतासु भगवता उक्तम् एकस्मिन् अपि क्षणे अकर्मकृत् स्थातुं न शक्यते केनापि। कश्चित् क्षणमपि जातु तिष्ठत्य कर्मकृत्, तो कर्म भविष्यति, क्लिष्टं वा भविष्यति अक्लिष्टं वा भविष्यति मिश्रं वा भविष्यति। तो तत्र कर्ता स्वतन्त्रः वर्तते।
वैयाकरणेषु स्वतन्त्रः कर्ता यदि केनचित् गोशृङ्गकया यदि गलचन्द्रिकया यदि किञ्चित् कार्यते तत् कर्म न भवति। जी तत्कर्म गदितं सद्भिः सांख्ययोगविचक्षणैः तत्प्रसूतं सुखं दुःखं तथा दुःखसुखात्मकम्। तो यदि क्लिष्टेन कर्मणा सुखं भवति, अक्लिष्टेन भवति क्लिष्टेन दुःखं भवति, क्लिष्टेन अक्लिष्टेन सुखं भवति, अशुक्लकृष्णैः क्लिष्टाक्लिष्टैः भवति सुखदुःखात्मकं मिश्रं भवति। विपाकस्त्रिविधः प्रोक्तः तत्त्वशास्त्रविशारदैः पुरा केवलं कर्म इति एव उल्लेखः आसीत्। अत्र कर्म विपाकः इति अधिकम्। जी कर्मणां विपाकः वासना आशया प्रोक्ता क्लेश कर्म विपाक एतावता 31तमे श्लोके व्याख्यातम्। क्लेश कर्म विपाक आशयः आशयः वासना आशया प्रोक्ता। ये कर्मणा यदि सुखेन यतो हि सर्वो जन हृदयतः सुखम इच्छति हृदयतः दुःखं निराचिकीर्षति अतएव हृदय एव अनेन वासनया प्रेरितः अग्रिमे कर्मणि प्रवर्तते। जी वासना तस्य प्रवृत्ति हेतुः प्रवृत्ति निमित्तं भवति आशयः। जी वासना आशयाः क्लेश कर्म विपाकजाः। कीदृशा आशया क्लेशेभ्यः कर्मभिः कर्मणां विपाकेभ्यः आशयाः भवन्ति। वासनाः जायन्ते। जी सा एव वासना आशया इति पदवाच्यम्। आसमन्तात् क्षीयते अंतःकरणवर्तिन्यः समन्तात् क्षेरते हिता। अंतःकरणवर्तिन्यः सा वासना समन्तात् क्षेरते हि तासु अंतःकरणवृत्तयः क्षेरन्ते। क्षेरन्ते अथ शयनार्थक धातु तस्मिन् क्षेरते ता वासना जन्यन्ते वासना नित्यं पंचभिः क्लेशपरिभिः। वासना कीदृशा भवन्ति? वासनानां सातत्यं भवति नित्यं पंचभिः क्लेशपर्वभिः अर्थात मोह महामोह अंध तामिश्र इत्यादि क्लेशपर्वभिः वासना नित्यं जन्यन्ते। सदृशारंभ हेतुश्च वासना कर्मणां तथा। वासना सदृश आरंभ हेतु सादृश्यम यत क्लिष्ट कर्म इत्यादि क्लिष्ट अक्लिष्ट मिश्र कर्मानुरूप येषाम् अनुरूप यत विपाकः भवति तदनुरूपा वासना जन्यन्ते। सुखादिवासना चैव विपाक्यैर्जन्यते त्रिधा चतुर्भिर्लक्षणैरित्थं भूता क्लेशादि नामकैः। इदानीं ये आशय अपरपर्यायः या वासना भवति सा वासना कथं भवति? त्रिप्रकारा भवति और चतुर्भिर्लक्षणैः इत्थं भूता क्लेशादि नामकैः चतुर्भिः लक्षणैः सा उपलक्ष्यते। पुनः कीदृशः आशयः? बन्धनी जीवकोशस्य तिरोभावाभिधाविधा। जीवकोशस्य बन्धिनी भवति। जीवकोशः भवति येन पाशबद्धो भवेत् जीवः पाशमुक्तो सदाशिवः। तो बन्धनी जीवकोशस्य तिरोभावाभिधाविधा शक्त्या अनयैव बद्धानां जीवानां मम नित्यदा सान्तत्येन। ये संततिः इत्यस्य भावः सन्तानं सान्तत्येन प्रवर्तन्ते मम सृष्ट्यादिशक्तयः सृष्टिशक्तिर्द्विधा सा मे शुद्ध्या शुद्धविषन्मया। तो ये आशयः भवति जीवकोशस्य बन्धनी। जीवको उल्बण बन्धनं भवति यदि यथोल्बेणावृतं गर्भं तथा तेनेदमावृतम् इत्यादिवत् जीवकोशः भवति। अविद्या काम कर्म इत्यादिभिः जीवाः यथा निबद्धाः
आत्मनः नित्यशुद्धबुद्धमुक्तचैतन्यभावात् पृथक् भूत्वा संकुचिताः कर्तृत्व भोक्तृत्व सुखित्व दुःखित्व संसारित्वादि भावं प्राप्नोति इत्येव जीवकोशस्य बन्धनं। तत् कथं भवति? वासनया, वासना नाम आशयेन भवति। सुखादिवासना, दुःखस्य वासना इत्यादिभिः या आशयः भवति, अविद्या किम् अस्मिता रागद्वेष अभिनिवेश इत्यादिभिः, तो अभिनिवेश आशयः, क्लेश कर्म विपाक आशयः, आशयैः आशयः भवति वासना, तेन तया वासनया जीवकोशे जीवः बद्धः भवति। शक्त्या अनयैव बद्धानां जीवानां मम नित्यदा बन्धनी जीवकोशस्य तिरोभावाभिधाविधा। तिरोभावरूपिणी या मम शक्तिः वर्तते, अनया एव जीवानां नित्यबन्धनकरी अहं भवामि इति एतावता प्रोक्तम्। जीवस्य भगवत् चित्तशक्तिरेव किञ्चित् चैतन्यभावात् अवतीर्णः अंतःकरणादि संसर्गेण किञ्चित् कठिनतां प्राप्तः जीव इति भवति। चित्तं भवति, चित्त एव जीवः, चित्ते तस्य चैतन्यं जीव भवति, चिदाभासः। सान्तत्येन परिवर्तन्ते मम सृष्ट्यादिशक्तयः। तदनन्तरं येषां सन्ततिः यद्वा सातत्येन, पाठान्तरे सातत्येन यद्भवति तत् मम सान्तत्येन प्रवर्तन्ते मम सृष्ट्यादिशक्तयः सृष्टिस्थिति लय सृष्टिस्थितिसंहार देवोत्थान अनुग्रह शक्तयः सान्तत्येन प्रवर्तन्ते। येषां चक्रम् अविरतं प्रवर्तते। सृष्टिशक्तिर्द्विधा एकैकं कृत्वा इदानीं सृष्टिशक्तिः द्विप्रकारा, शुद्धि अशुद्धिवशात्मया। शुद्धि सृष्टिशक्तिः, शुद्धि सृष्टिशक्तिः, अशुद्ध सृष्टिशक्तिः। विविच्य दर्शिता सा तेसा पुनः सप्तधा स्थिता। सा सृष्टिशक्तिः मया पुरा विविच्य विस्तरेण पुरा प्रोक्तं गताध्याये। अनिशं क्रियते सा तेसा पुनः सप्तधा स्मृता। सृष्टिशक्तिः सप्त इदानीं पुनः सप्त प्रकारा भवति। अनिशं क्रियते त्वेका प्राजापत्येन कर्मणा षट्कोश संभवा स्त्वन्यात् तत्काल समुद्भवा। सर्गक्रमे प्रकृत्युत्थे सृष्टिर्ज्ञेया त्रिधा पुनः। तो षट्कोश संभवा शक्ति ही आसीत। शक्ति ही प्राणः और महाभूतानि इंद्रियाणि भूतानि तन्मात्रा पंचभूतानि षट्कोश संभवास्त्वन्याः। षट्कोशानां संभवः इत्येषां भवति। यद्वा षट्कोशेभ्यः सृष्टिकाले पुरा सृष्टि अस्मिन् लक्ष्मीतन्त्रे यत् सृष्टिक्रमः निरूपितं तेभ्यः सम्भूताः तत्तत्कालसमुद्भवा सर्गक्रमे प्रकृत्युत्थे सृष्टिर्ज्ञेया त्रिधा पुनः। द्विप्रकारा सृष्टि शुद्धरूपा अशुद्धरूपा पुरा प्रोक्तम्। तत्र पौर्वापर्य किम् अस्य उपस्थितिः स्यात् एव प्रकरणानां। तो सर्गक्रमे सा सृष्टिः द्विप्रकारा भवति। त्रिप्रकारा भाविकी सृष्टिः, लैंगिकी सृष्टिः, भौतिकी सृष्टिः। तथा न्यग्रोधधानायां त्रैगुण्ये प्रकृतौ तथा यथा या स्थितिर्महदादेः सा भावसृष्टिर्निगत्यते। भावसृष्टिः किं भवति? यथा न्यग्रोध बटधान्यकणिकायां या सृष्टि यथा त्रिगुणात्मिका प्रकृतिः निगृहीता भवति और महदादेः या सृष्टिर्भवति। महत् अहंकार, अव्यक्त महत् अहंकार। तत्र अव्यक्तरूपः केषाञ्चित् मते न्यग्रोध बीज एव, न्यग्रोधधानिका एव अव्यक्तरूपा। यद्वा न्यग्रोध यथा न्यग्रोधधान्ये न्यग्रोधवृक्षः भवति, बीजरूपेण निहितं भवति, तथैव भाविकी सृष्टिः भाविक्यां सृष्ट्यां त्रिगुणात्मिका प्रकृति निगृहीता भवति।
So सा स्थितिर्महदादेः सा जी भावसृष्टिर्निगद्यते। महदादीनां महत् महत् अव्यक्त अहंकार इति तिसॄणां या सृष्टिर्भवति तस्याः नाम भावसृष्टिः। स्पष्टं जातम्? जी जी समष्टिव्यष्टिभेदेन स्वामी जी। लिंगं यत् सृज्यते मया विराजश्च तथान्येषां भूतानां लिंगजां। इदानीं लैंगिकी सृष्टिः किं भवति? समष्टिव्यष्टिभेदेन लिंगं यत् सृज्यते मया। समष्टिलिंगः भवति सूत्रात्मा हिरण्यगर्भः, प्राणशरीराभिमानी जी हिरण्यगर्भः स ब्रह्मादि स्तंभपर्यन्तान् व्याप्य तिष्ठति। तर्हि एव अस्य सूत्रवत् व्याप्नोति, तस्य नाम सूत्रात्मा। तद्भवति समष्टि समष्टिलिंगशरीराभिमानी सूत्रात्मा। व्यष्टि सूत्रा व्यष्टिशरीर लिंगशरीराभिमानी भवति सूक्ष्मशरीरम्। तस्मिन् भवति पंचेन्द्रियाणि ज्ञानेन्द्रियाणि और मनबुद्धि पंचप्राण सप्तदशकं भौतिकं लिंगं शरीरं। जी तो उभयोः समष्टिव्यष्टिभेदेन लिंगं यत् सृज्यते मया विराजश्च तथान्येषां भूतानां लिंगजातु सा। भावसृष्टिः प्रोक्ता, इदानीं लिंगजा सृष्टि। लिंगजा सृष्टिर्किं भवति? समष्टिरूपेण लिंगं व्यष्टिरूपेण लिंगं व्यष्टि इत्यस्मिन् पुर्यष्टकं यद्वा सूक्ष्मशरीराभिमानी लिंगात्मा और समष्टि इत्यस्मिन् प्राणशरीर समष्टि प्राणाभिमानी सूत्रात्मा। तो उभयोः सृष्टिः मया नाम महालक्ष्म्या भगवत्या एव भवति, महालक्ष्मीतः एव भवति। जी विराजश्च तथान्येषां भूतानां लिंगजातु सा। अन्येषां भूतानां या विराट सृष्टि, स्थूल भाविकी सृष्टि स्पष्टं जातम्। जी लैंगिकी सृष्टिः स्पष्टं। या सृष्टिर्महदादि सा भावसृष्टिर्निगद्यते। इदानीं भावसृष्टिः, लिंगसृष्टिः, इदानीं भौतिकी सृष्टिः। भौतिकी सृष्टिर्भवति अन्येषां भूतानां या लिंगजा सृष्टिर्भवति महदाद्या विशेषान्ता विंशतिश्च त्रयश्च ते। जी विराट सृष्टिः यत् तथा अन्येषां भूतानां या लिंगजा सृष्टिर्भवति लिंगशरीरात् विराट इत्यस्य उत्पत्तिर्भवति। सा विराट सृष्टिः कथं भवति? महदाद्या विशेषान्ता। महत्तत्वम् आरभ्य महत् अहम् और किं भवति? अहंकारः, त्रिविधः अहंकारः, त्रिविधे अहंकार राजस वैकृतिक और तामस अहंकार पर्यन्तं 20 पंचमहाभूत पर्यन्तं विशेषान्ताः ये 20 त्रयश्च ये 23 प्रकाराः भवन्ति। 23 प्रकाराः भवति विराट सृष्टि। विराज न भौतिकी सृष्टि। भौतिकी सृष्टि पदार्थालिंगदेहस्था विराजः परिकीर्ति। विराट इति पदेन किम् अभिप्रेतं? लिंगदेहस्था सूक्ष्म शरीरे ये पदार्थाः सन्ति तेषां नाम भवति विराट। विराजः इति बहुवचनं। खानां समष्टिभूतानां तथा अन्तःकरणस्य च। समष्टिभूतानां खानां व्यष्टिखानने श्रोत तग्जिह्वा रसना घ्राण वाक्पाणिपादवस्थ पायुः व्यष्टि। समष्टि भवन्ति दिशा वायुः सूर्यः वरुणः, घ्राणे भवति अश्विनी कुमारौ अग्निः, हस्तस्य इन्द्रः, विष्णुः, यमः, प्रजापतिः। अन्तःकरणस्य अत्र अन्तःकरण त्रिविधम् एव अत्र स्वीकृतं, क्वचित् चतुर्विधम् अपि वर्तते। मनबुद्धि चित्त अहंकार यद्वा मनबुद्धि अहंकार मात्र त्रिधा स्थितस्य ये अंशा प्रतिजीवं व्यवस्थितम्। स्थूलानां चैव भूतानां ये सूक्ष्मा कीर्तिता पुरा सूत्रात्मा लिंग शरीरे यत् सृष्टिः कीदृशी आसीत्? लैंगिकी सृष्टि वर्णनावसरे या पुरा प्रोक्ता सा व्यष्टयो 18
अष्टादशेमाश्च क्लेशा कर्माणि वासना। ये पुरा यत् स्थूलानां चैव भूतानां ये सूक्ष्मा कीर्तिता पुरा प्रतिजीवं व्यवस्थिताः। तो अस्य त्रिधा अस्य अंशाः स्थूलानां महाभूतानां ये सूक्ष्माः सन्ति अंशाः व्यष्टयो अष्टादश इमाश्च क्लेशा अष्टादश व्यष्टयः क्लेशाः कर्माणि वास क्लेशा पंचकेशाः कर्माणि कर्माणि त्रिविधकर्माः वासना आशयः विपाकः प्राणा पंचप्राणाः तदुद्दिष्टं लिंगं जीवगणाश्रयम्। जीवानां यत् आश्रयं भवति तत् लिंगशरीरम् इति प्रोक्तम्। तो आहत्य कति भवन्ति? 23 जी। ये गण्यतां कति सन्ति? व्यष्टयो अष्टादश इमाश्च अष्टादश व्यष्टयः पंचक्लेशाः जी। 32 कर्माणि वासना प्राणाः जी। आहत्य भवन्त्येव 23 जी। चित्शक्तयो हि लिंगस्थाः संसरन्ति यथा तथा शुद्धे हि भगवति ज्ञाने जाते सत्कर्म जीवानां विनिवर्तन्ते लिंगान्येतानि नान्यदा विराजस्थूल देहो यो ब्रह्मांडापरनामवान्। ये सत्कर्म ये शुद्धे भगवत ज्ञाने जाते भगवत तत्त्वस्य इदानीं ज्ञानं जायते ज्ञानं भवति। एवं मां विविक्तसेवी लघुभाषी यतवाक्काय मानसः चिन्तयेत् मामतन्द्रितः भक्त्या मद्भक्तिं लभते परां। भगवत भक्तिर्भवति भक्त्या माम् अभिजानाति भक्त्या भगवत तत्त्वं जानाति। यावान् यश्चास्मि तत्त्वतः भक्त्या माम् अभिजानाति यावान् यश्चास्मि तत्त्वतः ततो मां तत्त्वतो ज्ञात्वा विशति तदनन्तरम्। शुद्धे हि भगवत ज्ञाने जाते सत्कर्म तत्त्वं भवति सत्कर्म। विविक्त देश सेवित्वम् अरतिर्जन संसदि इत्यादिवत् सत्कर्मं कुर्वतां भगवत ज्ञानं जायते। जीवानां विनिवर्तन्ते लिंगान्येतानि नान्यथा। जीवानां सूक्ष्म शरीरं विनिवर्तन्ते अर्थात सूक्ष्म शरीरस्य विनिवर्तनं नाम स्थूले बहिर्मुखतया स्थूले अवस्थिति स्थूले अभिमानित्वं नहीं किंतु सूक्ष्म शरीरम् अस्य श्रीमद्भागवती जीवकोशस्य उच्छेद इति अस्य प्रक्रियायाः नाम भवति। तस्य जीवकोशः सूक्ष्म शरीरः नावशिष्यते कारणे शरीरे परतत्त्वे तस्य लयः भवति इत्येव लिंगानि विनिवर्तन्ते। यद्वा जीवानां व्यष्टि लिंगशरीराणां सूत्रात्मनि समष्टि लिंगशरीरे समष्टि सूत्रात्मनि तस्य ऐक्यं भवति लयः भवति। जीवानां विनिवर्तन्ते लिंगान्येतानि नान्यथा विराजस्थूल देहो यो ब्रह्मांडापरनामवान्। तो यो विराजः नाम भवति स्थूल देह भौतिकं देह तस्य ब्रह्मांड एव विराट इत्यस्य पर्यायः। तो तस्मिन् विराटे किं भवति? चतुर्विधानि चान्यानि शरीराणि शरीरिणां चतुर्विधानि शरीराणि अंडज उद्भिज स्वेदज अंडज चतुर्विधा भवन्ति। जी। अंडज उद्भिज स्वेदज अंडज चतुर्विधा भवन्ति जीवानि। तो चतुर्विधानि चान्यानि शरीराणि अन्यानि अपि ये शरीरिणाम् अन्यानि अपि योग और स्थानी धर्म इत्यादि रीत्या योगिनां चित्त व्यूह निर्माण काय व्यूह निर्माण इत्यादि रीत्या अन्यानि अपि शरीराणि भवन्ति। तं व्यपेक्षकोक्तम् अन्यानि शरीराणि येषामे भौतिकी सृष्टि इदं सृष्टिचिन्तनम्। एतावता सूक्ष्म कारण सृष्टि इत्यस्य चिन्तनं कृतम्। सृष्टिः स्पष्टं जातम्। एतावता
जी दशश्लोकेभ्यः सृष्टिकृत्यस्य निरूपणं जातम्। स्थितिर्नाम तृतीया में शक्तिर्याते पुरोदिता तस्या स्वरूपं वक्ष्यामि तन्मे शक्र निशामय। तो स्थिति के सृष्टि तो प्रोक्तम, इदानीं स्थिति किं भवति? आद्यस्य सृष्टिक्षणो यस्तु संजिहीर्षा क्षणश्च यः तत्स्थैर्यकरणं नाम तयोरन्तरवर्तिनां। स्थिति किं? ये कालाध्वा भवता अधीतं तंत्रसारे कालाध्वा इति जी नाम अध्यायः आसीत्। तत् आद्यसृष्टिक्षणः यद्दिनं तत्र कालः अधिसंवत्सरो अजायत इति वेदे यद् लिखितम्, अधिसंवत्सरो अजायत, अधिसंवत्सरस्य जन्मस्य पूर्ववर्ती क्षणं भवति। पूर्ववर्ती कश्चित् क्षणं न आसीत्, जी उत्तरवर्ती क्षणं यद् भवति आद्यसृष्टिक्षणः, और एक अपरः भवति सञ्जिहीर्षाक्षणः। सञ्जिहीर्षाक्षणः तन्त्रशास्त्रे भवति सदाशिवस्य अन्तिमा कला। जी अस्य उच्चार तस्य वर्णस्य आकारादिवर्णानाम् उच्चारकालः कीदृशः भवति, हृदयम् आरभ्य द्वादशान्तपर्यन्तम् आद्यन्तकोटिनिवालनम् इत्यादीनां विस्तीर्णं वर्णनम् अस्माभिः अधीतं तन्त्रसारग्रन्थे। जी तो तत् स्थितिः भवति आद्यक्षणम् आहत्य अन्तिमक्षणम् आदाय तस्य अन्तरवर्ती क्षणस्य स्थैर्यकरणम्। जी आद्यसृष्टिक्षणस्य और सञ्जिहीर्षाक्षणः अन्तिमक्षणः। तो यत्र सृष्टिर्भवति देशकाल और वस्तु परिच्छिन्ना सृष्टिर्भवति। जी देशसापेक्षा, कालसापेक्षा, वस्तुसापेक्षा। कालसापेक्षा सृष्टेः भवति आदि सृष्टेः प्रथमक्षणः भवति सृष्टिक्षणः। जी यदानीं यस्मिन् क्षणे सृष्टिः सम्पूर्णं लीयते, सदाशिवे स्वकलान्ते लीयते सचराचरम्। सदाशिवस्य या षोडशी कला भवति, सप्तदशमी वा कला भवति, षोडशी कला तस्मिन् सम्पूर्णं लीयते, तद्भवति सञ्जिहीर्षाक्षणम्। तस्य अन्तर्वर्ती कालं भवति स्थैर्यम्। अन्तर्वर्तीकालस्य स्थैर्यकरणं भवति स्थितिकृत्यं। जी जी स्पष्टं? स्थितिकाल स्थिति जी जी स्वामी स्थैर्यकरणं स्थिति। यदि गद्ये प्रश्ने आयाति प्रश्नपत्रे किं नाम स्थितिः, आद्यसृष्टिक्षणम् आरभ्य सञ्जीर्षा सृष्टिक्षणान्तं क्षणान्तयोः आद्यसृष्टिक्षण सञ्जिहीर्षाक्षणयोरन्तर्वर्ती कालस्य स्थैर्यकरणं नाम भवति स्थितिः। स्थितिकाल नानारूपैर्मदीयैः सा स्थितिशक्तिः परा मम, विष्णुना देवदेवेन मया चैव तथा तथा। या स्थितिः कथिता सा तु प्रथमा तत्त्वचिन्तकैः मन्वन्तराधिपैश्चैव द्वितीया परिकीर्तिता। स्थितिः द्वितीया भवति, द्विप्रकारा भवति। एकास्तु स्थितिः मया और भगवतः देवदेवेन स्थितिर्क्रियते। तत्र भगवान् यदानीं सृष्ट्योन्मेषेण भगवत्या यदानीं सृष्टिः क्रियते और यदानीं भगवान् योगनिद्रायाम् आस्ते, तस्य अन्तर्वर्ती या स्थितिर्भवति तत् सा स्थितिः द्वितीया भवति मन्वन्तराधिपैः। मन्वन्तरात् पूर्वं यथा इदानीं स्वावर्णिकः मन्वन्तरः भवति, ब्रह्मसावर्णी, विष्णुसावर्णी, रुद्रसावर्णी इत्यादि 14 मन्वन्तर द्वितयोरन्तर्वर्ती कालः। प्रथमं यदानीं मानवी सृष्टिः आरभ्यते, तस्य मानवी सृष्टेः अन्ते या सञ्जिहीर्षाक्षणं भवति, तस्य अन्तर्वर्ती कालस्य अन्तर्वर्तिनः यत् स्थैर्यं भवति, स्थैर्यकरणं भवति, तस्य नाम स्थितिः। एकः मया या सृष्टिः, मया नाम महालक्ष्म्या विष्णुना, भगवतः विष्णुना सह मया, अर्थात् तत्र माया इति पदेन महालक्ष्म्या निर्देशः।
महालक्ष्म्या या सृष्टिः क्रियते सा सृष्टिः और एक प्रकार द्वितीया या मन्वन्तराधिपैः या सृष्टिः क्रियते सा द्वितीया। यथा सप्तशती पाठे भवति सृष्टिः सावर्णिः नाम सावर्णिः इदानीं वैवस्वतमन्वन्तरः चलति। वैवस्वतमन्वन्तरानन्तरम् अर्थात वैवस्वतमन्वन्तरस्य आरम्भे और सावर्णि वैवस्वतमन्वन्तरस्य अन्तिमे अन्तर्वर्ती यत् स्थैर्यकरणं भवति तस्य नाम स्थितिः। यद्वा अग्रिमायाः ये सप्तशत्याः सावर्णिमन्वन्तरस्य सृष्टिकालात् पूर्वं तर्हि एव सप्तशत्यां भविष्यद्वृत्त्या लिखितं सावर्णिर्भविता मनु। सावर्णिमन्वन्तरस्य आरम्भे सावर्णिमन्वन्तरस्य अनन्तरम् अस्य अन्तर्वर्तिकालस्य स्थैर्यकरणं भवति द्वितीयप्रकारः स्थितिः। द्वितीयप्रकारः स्थितिः मनुपुत्रे स्त्रियान्या क्षुद्रैरिति चतुर्विधः। मनुपुत्रैः ये मानवाः मनोः अनन्तरं भवति ऋषिसृष्टिर्भवति। मनुपुत्राणां प्रथमा सृष्टिः यद् भगवता भगवत्याः साकं या सृष्टिः कृते प्रथमा स्थितिः। द्वितीया स्थितिः 14 मनुभिः मन्वन्तरारम्भे मन्वन्तरान्ते या स्थैर्यकरणं भवति सा द्वितीया स्थितिः। तृतीया मनुपुत्रैः मनोः शतरूपायाः इदानीं वैवस्वतमनोः भार्यायाः शतरूपा इति नाम भवति। येषां पुत्राः भवन्ति मानवाः। मानवी सृष्टि मनुः इक्ष्वाकुः इत्यादि क्रमेण इक्ष्वाकुः मनोः पुत्रः आसीत्। सृष्ट्वे तस्य स्थितिं चिकीर्षुः प्रजापतीन् तत्र मरीच्यादि मरीचि पुलह क्रतु भृगु अंगिरसा ये अंगिरा कति सन्ति जमदग्निः भरद्वाजः वसिष्ठः येषां द्वारेण भवति तृतीया सृष्टिः। चतुर्थी सृष्टिः क्षुद्रैः तत् मैथुनी सृष्टिः स्त्रीपुं संयोगेन यद्वा प्राणिनाम् अन्योन्य संयोगेन या भवति सा भवति चतुर्थी। और ये संहृति शक्ति चतुर्विधा संहृति शक्ति स्थितिः प्रोक्ता इदानीं संहृति मनुपुत्रेभ्यः या क्रियते सा तृतीया क्षुद्रैः चतुर्थी और चतुर्थी संहृति शक्ति तस्या भेद। अच्छा ये चतुर्थी संहृति शक्ति अग्रे वक्ष्यते। ये मनुपुत्रैः तृतीये क्षुद्रैः यत् क्रियते सा स्थितिः मनुपुत्रैः चतुर्थी क्रियते। चतुर्थी संहृति शक्तिः इदानीं चतुर्थी। प्रथमा सृष्टि द्वितीया स्थितिः तृतीया नहीं प्रथमा एभ्यः किं प्रोक्तं तिरोधान शक्ति। अत्र क्रमः एवं वर्तते महालक्ष्मीतन्त्रे यतो हि आगमिकत्वात् तत्र क्रमः अपि आगमात् एव ज्ञायते। प्रथमः तिरोधानं द्वितीया सृष्टिः तृतीया स्थितिः चतुर्थी संहृतिः। सा संहृति चतुर्विधा भवति। नाशो जरायुजादीनां भूतानां नित्यता तु या सा नित्या संहृतिस्त्वन्यः शक्रनैमित्तिकी स्मृता। एकः नित्या संहृति ये जरायुजाः अंडजा स्वेदजा उद्भिजाः इमे जायन्ते म्रियन्ते प्राणिनः येषां या संहृतिः भवति सा प्रथमा। द्वितीया संहृति नित्या संहृति द्वितीया नैमित्तिकी संहृति। केनचित् निमित्तेन या संहारः भवति तत् नैमित्तिकी संहृतिः। त्रैलोक्य विषया सा तु ब्रह्मस्वापहेतुका। तो त्रिलोकेषु इदानीं ब्रह्मणः अर्थात प्रथमा संहृतिर्भवति भूतप्रलयः। पुराणेषु भूतप्रलयः ये प्रतिपादितम् और द्वितीया संहृतिर्भवति ब्रह्मणः इदानीं निद्रा। ब्रह्मणः प्रतिदिनात्यये ब्रह्मणः चतुर्युगसहस्रेण अहर्ब्रह्माणमुच्यते।
चतुर्युगीनाम् अनन्तरे ब्रह्मणः शयनं भवति, निद्रा आयाति। ब्रह्मणः किं जी। भवति, रात्रिर्भवति। तो एक रात्रि। चतुर्युगेरनन्तरं ब्रह्म प्रस्वापिका या त्रैलोक्य विषया, अर्थात यत्र ब्रह्मणः प्रस्वापकाले भूरादिलोकानां ब्रह्मणि लयः भवति। तृतीया प्राकृति प्रोक्ता, जी। नैमित्तिकी द्वितीया। तत्र जी। प्रलये संहारे हेतुः ब्रह्मणः जी। निद्रा, ब्रह्मणः ब्रह्म प्रस्वाप तत्र हेतुः। जी। तृतीया प्राकृति संगृति, प्राकृति संगृति महदादि व्यपाश्रया। प्राकृति संगृति भवति प्रकृति संबंधी, प्राकृति अहंकारः महत्तत्वे, महत्तत्वम् अव्यक्ते, अव्यक्तः स्व कारणे भगवति, यद्वा प्रकृति, प्रकृति जी। मूल प्रकृतौ तस्य लयः भवति, प्रकृत्यां लयः भवति। प्रासूति च चतुर्थी स्यात्, अव्यक्त विषया तु सा, मायी च पंचमी प्रोक्ता, प्रसूति विषया तु या। अत्र चतुर्विधा, तृतीया और चतुर्थी प्रासूति संहृति। महदादि तृतीया एकाः नित्या संहृतिः, द्वितीया नैमित्तिकी संहृतिः, तृतीया प्राकृति संहृतिः, चतुर्थी प्रासूति संहृतिः। अव्यक्त विषया तु सा, तत्र अव्यक्ते अव्यक्ताद् व्यक्तयः सर्वे प्रभवन्त्यः रागमे, रात्र्यागमे प्रलीयन्ते तत्रैव अव्यक्त संज्ञके। इदानीं ब्रह्मणः निद्रायां ब्रह्माजी यदानीं स्वपिति तदानीं भवति प्राकृति, न तदानीं भवति नैमित्तिकी, और यदानीं ब्रह्म अव्यक्ते यदानीं प्रकृति सम्पूर्णं लयम् आयाति, रात्र्यागमे प्रलीयन्ते तत्रैव अव्यक्तसंज्ञके, तत्र भवति प्राकृति। प्रासूति चतुर्थी स्यात्, सा प्रासूतिः प्रासूति संहृति। प्रासूति मन्ये तर्ह्येव भवति, यतो हि तस्मादेव प्रसवः भवति, यतः निर्गच्छति तत्रैव लयं भजति। मायी सा पंचमी प्रोक्त, प्रसूति विषया तु सा। यदि अव्यक्त संबंधिनी या संगृतिः सा प्रासूति इति नामधेयः, माया संबंधिनी या प्रसूतिः सा भवति पंचमी प्रसूति। प्रोक्त प्रसूति विषया तु सा भवति पंचमी संगृति। शाक्ति षष्ठी तु विज्ञेया, माया सविषया तु सा, सप्तम्याम् अंतिकी प्रोक्ता, विलयो योगिनां मयि। तो एतावता पंच इत्येते स्वरसतो विभवन्ति। पंचविधा संगृतिः स्वयं भवति, तत्केनापि कर्तुं कारयितुं न शक्यते। रात्र्यागमे प्रलीयन्ते तत्रैव अव्यक्त संज्ञके। मायया संपूर्णं जायते, मायायाम् एव संपूर्णं प्रविलीयते, सा भवति पंचमी संगृति। किन्तु शाक्तीया संगृतिर्भवति, सा शाक्ती संगृतिः योगाभ्यासीनां योगिनां भवति। तो योगिनां मयि विलयः भवति। तत्र पुरुषार्थशून्यानां चितिशक्तिः कैवल्यम् इति योगसूत्राणाम् अन्तिमे यत् कैवल्यं यथा परिभाषितं तद्भवति षष्ठी संहृतिः। षष्ठी संहृतिः तस्यैव शाक्ती संहृति इति नामधेयः। यतो हि गुणानां प्रतिप्रसवे चितिशक्तिः, चिति इत्यस्मिन् सम्पूर्णं प्रविलीयते। सूक्ष्माणि विनिवर्तन्ते शरीराणि तदा सदां। शाक्त्यां षष्ठ्यां यदानीं संहृत्यां सूक्ष्मशरीराणि विनिवर्तन्ते। सूक्ष्माणि विनिवर्तन्ते। अत्र निवर्तनस्य प्रतियोगित्वं विनिवर्तनं। भवतां पाठे हिंदी वर्तते? हिंदी वर्तते। अस्य
केवलं विनिवर्तन्ते अस्य पठ्यताम् अर्थः अन्तिमस्य। सत्कर्मियों के शरीर में यह सूक्ष्म रूप में प्रवर्तमान रहती है। अच्छा अच्छा। इन 7 प्रकार की संघार शक्तियों को मैंने प्रकट किया है। 5वीं शक्ति सूक्ष्माणि अनुग्रह नाम की है। विनिवर्तन्ते शरीराणि तदा सताम्। अत्र पौर्वापर्य विरोधा आयाति अस्य अनुवादे। जी या षष्ठी माया सविषया माया युक्ता या सप्तमी आत्यंतिकी या संगतिर्वर्तते तत्र योगिनः मयि अर्थात मयि महालक्ष्मी रूपिण्यां योगिनः प्रविलीयन्ते। सूक्ष्माणि शरीराणि तदा विनिवर्तन्ते तथा न विनिवर्तन्ते तस्मिन् दशायां सूक्ष्म शरीराणि मयि भगवत्यै पराम्बिका महालक्ष्म्यां प्रविलीयन्ते। जी एषा सप्तविधा शक्र संगृतिस्ते मयोदिता पंचम्यनुग्रहाख्या मे शक्तिर्व्याख्याम्यमां शृणु। तत्र पंचानां जी तिरोभाव सृष्टि स्थिति संहार इति चतुर्णां कृत्यानां निरूपणं जातं। जी पंचमस्य अनुग्रहाख्यस्य पंचमस्य तत्र व्याख्या जी 13 अध्याये भविष्यति। एतावता जी जी अत्र केवलं क्रमः वर्तते। सर्वादौ तिरोधानं भवति तदनन्तरम् अवशिष्टानां गणना क्रियते इत्येव अत्र वैशिष्ट्यं वर्तते। अन्यथा तु अन्यत्र आगमान्तरेषु तु यथावत् आदौ सृष्टिः स्थितिः संहार तिरोधान इत्येव अनुग्रह इत्येव क्रमः सर्वत्र स्वीकृतम् अस्ति। ओम नारायणः परो व्यक्तात् अण्डमव्यक्तसम्भवं मण्डस्यान्तस्तिमिमे लोकाः सप्तद्वीपा च मेदिनी। नारायण नमो नमः। प्रणम्यन्ते स्वामी।